व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य द्वितीयपादस्य विचारः चलति। अद्य चेलखेटकटुककाण्डं गर्हायाम् अकर्मधारये राज्यं कुण्डं वनं गतिकारकोपवदात् कृत् इत्येतेषां सूत्राणां व्याख्यानं जायमानं विद्यते। प्रथमं सूत्रं वर्तते चेलखेटकटुककाण्डं गर्हायाम् अपरं च अकर्मधारये राज्यम् इति सूत्रद्वयमादाय एतद् भाष्यं वर्तते। अतः पूर्वम् अनयोः सूत्रयोः विषये यत् काशिका व्याख्यानं तत्पूर्वं वयं विचारयामः। चेलखेटकटुककाण्डं गर्हायां सूत्रं कथयति। चेलशब्दात् खेटशब्दात् चेलशब्दः खेटशब्दः कटुशब्दः काण्डशब्दः एते यदा उत्तरपदानि भवन्ति तदा तत्पुरुषे समासे गर्हायां गम्यमानायाम् एतानि उत्तरपदानि आद्युदात्तानि भवन्ति। यथा पुत्रचेलं भार्याचेलम्। अत्र पुत्रस्य चेलं भार्यायाः चेलम् इति विग्रहे अत्र षष्ठी समासः। अत्र किं नामधेयम् एतस्य? अत्र षष्ठी समासः उत्तरपदम् अत्र चेल इति वर्तते। तत् उत्तरपदं चेल इति आद्युदात्तं भवति अनेन सूत्रेण। चेल शब्दः अत्र कस्य अर्थस्य वाचकः इति पूर्वं विचारणीयं वर्तते। चेल शब्दः तुच्छवाची वर्तते। अतः पुत्रचेलं तेलवत् तुच्छं चेलवत् तुच्छम् इत्यर्थः। एवं रूपेण अत्र एतस्य अर्थोऽपि कथितः वर्तते। उपानत्खेटं नगरखेटम्। अत्र खेट शब्दः यः वर्तते सः तृणनाम वर्तते। अर्थात् तद्वत् दुर्बलं यत् वर्तते। यथा उपानत् खेटम् अर्थात् उपानत् खेटवत् दुर्बला वर्तते। नगर खेटम् नगरः खेटवत् लघु वर्तते। दधि कटुकम उदश्वित कटुकम इत्यत्र कटुक शब्दः अस्वादुवाचकः वर्तते। तो दह्नः कटुकम उदश्वितः कटुकम इति विग्रहे अत्र षष्ठी समासः। एवं भूतकाण्डं प्रजाकाण्डम्। अत्र काण्ड शब्दः अत्र पीडाकरस्य वाचकः अथवा शरनाम वर्तते। यथा सत्त्वपीडाकरम् एवं भूतकाण्डं प्रजाकाण्डं। चेलादीनां सादृशे पुत्रादीनां गर्हः। चेलादीनां सादृशे अत्र पुत्राणां गर्हः अत्र प्रतीयते। तत्र पुत्रः चेलमिव इति विगृह्य व्याघ्रादि आकृतिगतत्वात् तत्र उपितं व्याघ्रादिभिः समस्यते इति सूत्रेण अत्र समासः वर्तते। गर्हायां किं परमचेलम्। अत्र गर्हः नास्ति। अतः अनेन सूत्रेण अत्र उत्तरपदस्य
आद्युदात्तता न भवति। एवं रूपेण एतस्य सूत्रस्य विषये अत्र विचारः काशिकाकारेण कृतः। अपरं सूत्रं यद्वर्तते अकर्मधारये राज्यम् अर्थात कर्मधारये वर्जिते तत्पुरुष समासे राज्यम् इत्येतत् उत्तरपदम् आद्युदात्तं भवति। यथा ब्राह्मणराज्यं क्षत्रियराज्यं, ब्राह्मणानां राज्यं क्षत्रियाणां राज्यम् इति ब्राह्मणराज्यं क्षत्रियराज्यम्। अत्र राज्यशब्दः आद्युदात्तः भवति। अकर्मधारयितुं परं राज्यम्, अत्र कर्मधारय समासः वर्तते। एतत् सूत्रस्य प्रवृत्तिः न भवति, फलतः एतत् श्रुतं समासान्तोदात्तं भवति परं राज्यम् इति पदम्। चेल राज्यादि स्वरात् अव्यय स्वरः भवति पूर्ववृत्तिषेधे। चेल राज्यादि स्वरात् यदा अव्यय स्वरः स पूर्वप्रतिषेधेन भवति। अव्यय स्वरस्य विधायकं यत् सूत्रं वर्तते तदस्ति तत्पुरुषे तुल्यार्थ तृतीया सप्तम्यानाप्य द्वितीया कृत्याः। एतत् सूत्रं पूर्वपद प्रकृतिस्वरं विदधाति इति एतस्य तात्पर्यं। तत्प्रवाद्य अत्र तत्र चेलादिस्वरात् अत्र चेलादिस्वरस्य प्राप्तिः वर्तते, अव्ययस्वरस्य प्राप्तिः वर्तते, परत्वात् तत्र अव्ययस्वरः भवति। एवं अत्र चिन्त्यता। अधुना वयं तत्र पश्यामः भाष्यग्रन्थ, भाष्य कीदृशः विचारः समागतः। भाष्यकारः एतद्विषये एतदेव कथयति यत् चेल खेट कटुक काण्ड राज्य एते शब्दाः यदा उत्तरपदत्वेन वर्तन्ते तत्र अव्ययसमासः वर्तते। अस्याम् अवस्थायाम् अव्ययस्वरः परत्वात् प्रबाध्य प्रवर्तते, अर्थात् चेल घटु इति सूत्रं प्रबाध्य अव्ययस्वरः प्रवर्तते। विप्रतिषेधः कथं भवति? यतो हि अन्यत्र लब्धावकाशो एकस्मिन् युगपत् प्रवृत्तिः विप्रतिषेधः इति नियमः वर्तते। अतः कस्य च कुत्र कुत्र चरितार्थता वर्तते। तेन चेल खेट कटु काण्डं गर्हायाम् इति सूत्रं भार्या चेलं पितृचेलं ब्राह्मण राज्यम् इत्यत्र चरितार्थम्। एवमेव अव्ययस्वरः निष्कौशाम्बिः निर्वाराणसी इत्यत्र चरितार्थः। अत्र कुचेलं कुराज्यम् इत्यत्र उभयोः प्राप्तिर्भवति। यतो हि अव्ययस्वरस्य विषये उक्तं वर्तते नय कुय निपातानाम्, अर्थात नय स्वरः यत्र पूर्वपदत्वेन भवति, नु शब्दः नय शब्दः कु शब्दः, एवं तत्र निपात शब्दाः भवन्ति। तत्र यः समासः तत्र पूर्वपदप्रकृतिस्वरः भवति तत्पुरुषे द्वितीया तृतीया सप्तम्यादि इति सूत्रेण। अत्र परत्वात् कुचेलं कुराज्यम् इत्यत्र अव्ययस्वरस्य स्वरः भवति, अव्ययस्वरः भवति विप्रतिषेधः। स तर्हि पूर्वप्रतिषेधो वक्तव्यः उच्यते न वक्तव्यः। यदि पूर्वप्रतिषेधः, यतो हि एतत् सूत्रं परशास्त्रं वर्तते, तत्पुरुषे इति सूत्रं पूर्वशास्त्रं वर्तते। कारणं किमस्ति यत् एतत् सूत्रं चेल खेट कटुक काण्डम् इति षष्ठाध्यायस्य द्वितीयपादस्य 26+100 सूत्रं वर्तते। तत्पुरुषे तुल्यार्थ तृतीया सप्तमानाव्यय द्वितीया कृत्या इति सूत्रं षष्ठाध्यायस्य द्वितीयपादस्य द्वितीयं सूत्रं वर्तते। अतः बहुपूर्वं वर्तते। अतः पूर्वप्रतिषेधः कथं भवितुम् अर्हति इति कृत्वा अत्र भाष्यकारः समाददाति। अत्र पूर्वविप्रतिषेध अत्र परविप्रतिषेधः इत्येव, किन्तु परशब्दः परोपदिष्टम् इदं सूत्रम् इति कृत्वा न प्रवर्तते। तो परशब्दः इष्टवाची, इष्टस्य प्रवृत्तिर्भवति। इष्टस्य परशब्दः इष्टवाची भवति। इष्टं शास्त्रं चेत् पूर्वशास्त्रं तर्हि पूर्वं शास्त्रं प्रवर्तते। इष्टं शास्त्रं चेत् परशास्त्रं तर्हि परशास्त्रं भवति। अतः अत्र परं भवति इष्टं भवति इत्यर्थः। तेन विप्रतिषेधे यत् परं यत् इष्टं तद् भवति
तेन अत्र अव्यस्वरस्य विधानं जायते। अग्रे सूत्रं वर्तते कुण्डं वनं। कुण्डं वनम् इति सूत्रविषये अत्र काशिकाकारः सूत्रमिदं व्याख्याति। कुण्डशब्दः अत्र कुण्डसादृश्येन वने वर्तते। कुण्डम् इत्येतत् उत्तरपदं वनवाचि तत्पुरुषे समासे आद्युदात्तं भवति। यदा दर्भकुण्डं, दर्भकुण्डम् इत्युक्ते दर्भवनं, शरकुण्डम् इत्युक्ते शरवनं। दर्भ इत्यनेन कुश इत्युच्यते, शर इत्यनेन लोकभाषायां शरपत इति कुज्यते। कुण्डम् इत्यत्र वनम् अर्थात् तेषाम् अत्यधिक समूहः वर्तते, तस्य विषये अयं शब्दः प्रवर्तते। अत्र कुण्डशब्दः आद्युदात्तः भवति। दर्भाणां कुण्डम् इति दर्भकुण्डं, शराणां कुण्डम् इति शरकुण्डम् एवं रूपेण षष्ठी तत्पुरुष समासः। वनम् इति किं? मृत्कुण्डम्। अत्र मृत्कुण्डम् इति कुण्डशब्दः अत्र भिन्नार्थे वर्तते, न तु तत्र वनार्थे वर्तते। कुण्डित शब्दः कुण्ड अर्थे वर्तते। एवं अत्र कुण्ड सादृश्यं मत्वा वने वर्तते। कुण्ड शब्दः वन सादृश्यात्, कुण्ड सादृश्यात् अर्थात् गहनं, यथा कुण्डं गहनं भवति तथैव तदपि गहनम् इति मत्वा अत्र वर्तते। एवं काशिका ग्रन्थे तस्य विषये अयं विचारः समागतः। भाष्यकारः अत्र कथयति कुण्डाद्युदात्तत्वे तत्समुदाय ग्रहणम्। कुण्डाद्युदात्तत्वे तत्समुदाय ग्रहणं कर्तव्यम्, अर्थात् वन समुदायवाची चेत् स कुण्ड शब्दः भवति तदा वक्तव्यम्। अतः वन समुदायवाची चेत् स कुण्ड शब्दः, तदा सः तत्र उत्तरपदत्वेन उपस्थितः आद्युदात्तः भवति इति तात्पर्यं वर्तते। कथमित्थम् उक्तम्? इहमाभूत् मृत्कुण्डम्। अत्र कुण्डशब्दः सामान्येन कुण्डवाची वर्तते, तत्र न भवति एवं रूपेण अत्र उच्यते। अग्रे तावत् अपरं सूत्रं वर्तते। अत्र कश्चन विषयात्र विचारणीयः वर्तते प्रदीप ग्रन्थे। प्रदीप ग्रन्थं तावत् पश्यामः। अत्र काशिका प्रदीपकारः कथयति कुण्डशब्दः सामान्येन भाजन विशेषवाची भवति। यथा लोकेऽपि प्रसिद्धं वर्तते, अत्र मृदा निर्मितं पात्र विशेषः कुण्डम् इत्युच्यते। समुदायवाची अपि वर्तते, यथा इक्षुकुण्डम् इक्षुसमुदायः। तत्र वनशब्देन भाजन विशेषवाची अत्र निवर्तते, सः न गृह्यते। वनशब्दः अत्र समुदायवाच्यपि वर्तते, आम्रवणम् एवं रूपेण तत्र स्थितिः वर्तते। जलपर्यायोऽपि अस्ति, तत्र जल विषये वर्तते। तत्र विषये तस्य यथा तटाकादयः विशिष्टाधार जलवाचिनः एवं कुण्डशब्दोऽपि वर्तते, यथा नीलकुण्डमिति ततश्च वनग्रहणेऽपि उपादीयते इति अत्र अतिप्रसङ्गः नास्ति इति कृत्वा अत्र कुण्डादिशब्दः द्विधात्तः भवति यदा समुदायवाची भवति। तत् शब्देन पूर्वपदार्थस्य परामर्शः अत्र जायते। वनसमुदायवाची अर्थात् वनमेव समुदायः इति वनसमुदायः वनशब्दवाच्यत्वाच्च वनं समुदाय इत्युच्यते। समुदायवाची अत्र वनशब्दः अत्र आश्रयणीयः, न तु उदकवाची वनशब्दः अत्र आश्रीयते। अत्र एतद् विषये कश्चन एवमपि वदति, वनानां समुदायः वनसमुदायः, तेन शरवणसमुदायः शरकुण्डशब्देन उच्यते। अत्र मृत्कुण्डम् इत्यत्र कुण्डशब्दः यतोहि अत्र वनवाची नास्ति, अपि तु भाजन विशेषवाची वर्तते, अतः तत्र न भवति। विशिष्ट संस्थानाधार जलवाची अत्र कुण्डशब्दः वर्तते। एवं रूपेण कैयटः तस्य व्याख्यानं कृतवान्। अग्रे तावत् सूत्रं वर्तते गतिकारकोपपदात्। अति महत्वपूर्णम् एतत् सूत्रम्। एतद्विषये अत्र काशिकाकारः वदति तत्पुरुषे इति वर्तते। तत्पुरुषे इत्यस्य अत्र अनुवृत्तिर्जायते। प्रश्नः भवति कस्मात् सूत्रात् अत्र तत्पुरुषे इत्यस्य अनुवृत्तिर्भवति। यतोहि
यानि सूत्राणि इतः पूर्वं पठितानि सन्ति तेषु एकं सूत्रं वर्तते पूर्वं समागतमासीत् तत्पुरुषे शालायां नपुंसके। तो तत्पुरुषे शालायां नपुंसके इत्यस्मात् सूत्रात् अत्र तत्पुरुषे इत्यस्य अनुवृत्तिर्जायते न बहुव्रीहौ इति। बहुव्रीहौ इत्यस्य अनुवृत्तिर्न भवति। यद्यपि बहुव्रीहि शब्दः शेतेर्नित्यावफच् बहुव्रीया भवसत् इति सूत्र इत्यस्मात् सूत्रात् पूर्वमेव पठितः वर्तते तथापि बहुव्रीहौ इति न अनुवर्तते अत्र। कथं गतेः कारकात् उपपदाच्च कृदन्तम् उत्तरपदं तत्पुरुषे समासे प्रकृतिस्वरं भवति इति विधानाय। तो गति शब्दः यत्र पूर्वपदत्वेन वर्तते कारकवाची शब्दः यत्र पूर्वपदत्वेन उच्यते तस्मात् उपपदात् गत्युपपदात् कारकोपपदाच्च यत् कृदन्तम् उत्तरपदं तत्पुरुषे समासे प्रकृतिस्वरं लभते। यथा प्रकारकः। प्रकारकः इत्यत्र प्र इति शब्दस्य कारक इति शब्देन अत्र कुगति प्रादेः इति सूत्रेण समासः वर्तते। एवं प्रकरणं प्रहारकः प्रहरणम् अत्र सर्वत्र अत्र गति समासः। तेन गतिकारकोपपदम् अत्र पदः अत्र प्रकारक शब्दः प्रकरण शब्दः प्रहारक शब्दः प्रहरण शब्दः एते शब्दाः वर्तन्ते। एते सर्वेपि अत्र किं भवन्ति अत्र उत्तरपदं यद् वर्तते तत्र समासे प्रकृतिस्वरं भवति अर्थात् उत्तरपद प्रकृतिस्वरस्य विधानं जायते। अत्र उत्तरपद प्रकृतिस्वरः कः स्यात्? अत्र पूर्वपद प्रकृतिस्वरस्य विधानम् अत्र किं करणीयम् इति प्रश्नः भवति। तदा एतद्विषये इदं चिन्तनीयमस्ति यत् ढोलु प्रत्ययः अयमपि लित् वर्तते। एवमेव ल्युट् प्रत्ययः सोऽपि लित् वर्तते। अतः अत्र लित् इति सूत्रेण स्वरव्यवस्था जायते। लित् इति सूत्रं किं करोति? कुत्र स्वरविधानं करोति? अत्र लिति स्वरः प्रत्ययात् पूर्वम् उदात्ततां विदधाति। यथा प्रकारकः इत्यत्र प्रकारकः इत्यत्र प्रत्ययः भवति अक् इति। ततः पूर्वं कः अच् वर्तते? का घटकः आकारः वर्तते। अतः अत्र का घटकः आकारः अत्र उदात्तः भवति। एवं करणम् इत्यत्रापि क घटकः आकारः प्रहारकः इत्यत्रापि ह घटकः आकारः प्रहरणम् इत्यत्र ह घटकः आकारः प्रत्ययात् पूर्वम् उदात्तं भवति। एवं रीत्या अत्र पूर्वप्रकृतिस्वर विधानेन प्रकारकः इत्यत्र का घटकः आकारः प्रकरणम् इत्यत्र क घटकः आकारः प्रहारणम् इत्यत्र ह घटकः आकारः प्रहरणम् इत्यत्रापि ह घटकः आकारः एते सर्वे उदात्ताः भवन्ति इति विषयः अयम् आगतः गत्युपपदस्य। अधुना कारकोपपदस्य विषये पलाशशातनः पलाशं शातयति पलाशशातनः श्मश्रु कल्पयति श्मश्रु कल्पनः एवं रूपेण अत्र वर्तते। अत्र पूर्वपदं यद्वर्तते तत्र कारकं वर्तते। अतः अत्र कारकोपपदात् अत्र कल्पनशब्दः अत्रापि पलाशशातनः इत्यादौ इति विषये अत्र पलाशानि शात्यन्ते येन सः पलाशशातनः एवं श्मश्रु कल्पते येन सः श्मश्रु कल्पनः। अत्र सर्वत्र अत्र युच् प्रत्ययः वर्तते। युच् प्रत्यय कृते सति अत्र अयं शब्दः भवति। अत्र इदमप्रवश्चनः इत्यत्रापि इदम अत्र तथैव अत्रापि इदमप्रवश्चनः इत्यत्रापि तथैव वर्तते। इदमं प्रवृष्यते येन असौ इदमप्रवश्चनः शल्यशातने धातु णिच अत्र प्रत्ययः सदेरगतौ इति ता इति भवति।
तेन एवं एतस्यापि स्वरूपं वर्तते। फलतः इदमप्रवशनः फलाश्चातनः श्मश्रुकल्पनः इत्यत्र सर्वत्र यूस् प्रत्यये कृते सति अयम् एते प्रयोगाः सिद्ध्यन्ति। अत्रापि शा घटकः आकारः श्मश्रुकल्पनः इत्यत्र क घटकः आकारः एते उदात्ताः भवन्ति पूर्वपदी स्वरविधानेन। ईषत्करः दुष्करः सुकरः अत्रापि सर्वत्र अत्र अच प्रत्ययः वर्तते। ईषत्करः दुष्करः सुकरः अत्र एतेषु स्थलेषु अत्र किं भवति? अत्र सर्वत्र तावत् अत्र गत्युपपदात् इति वर्तते। दुष्करः सुकरः अत्र ईषत्करः इत्यत्रापि उपदत्तं वर्तते। अत्रापि लिट् स्वरस्य व्यवस्था वर्तते। एवं अत्र चिन्तितमस्ति। इत्थं यतोहि अत्र ईषत्करः दुष्करः सुकरः इत्यत्र अच् प्रत्ययः नास्ति, अपि तु ईषत् दोषु कृच्छार्थेषु खल् इति सूत्रेण खल् प्रत्ययः वर्तते। खल्त्वात् तत्र लिट् स्वरत्वम् एतेषाम्। एवं प्रकारकः प्रकारकः प्रहारकः इत्यत्र लोल् प्रत्ययः, प्रकरणं प्रहरणम् इति ल्युट् प्रत्ययः, इदमप्रवशनः फलाश्चातनः इत्यत्र यतोहि अत्र फलाश्चातनः इत्यत्र ईषदृश इत्यत्र तु खल् प्रत्ययः भवति। एवं अत्रापि फलाश्चातनः श्मश्रुकल्पनः इत्यत्रापि ल्युट् प्रत्ययः एव कर्मणि ल्युट् प्रत्ययः। कर्मणि ल्युट् प्रत्ययः सत्त्वात् तत्र पुल्लिङ्गत्वं वर्तते। एवं एतस्वरूपम् अस्ति। इदमः प्रवश्चीयते अनेन इति करणे ल्युट् वर्तते। तेन इदं प्रश्नः पलाशः शात्यते अनेन इति पलाश्चातनः, श्मश्रुः कल्प्यते अनेन इति अत्र सर्वत्र करणे ल्युट् प्रत्ययः। क्षम्यताम्। एवं एतस्य विषये विचारः। अथ च ईषत्करः दुष्करः सुकरः इत्यत्र अत्रापि खल् प्रत्ययः। तो एवं रूपेण अत्र सर्वत्र लिट् स्वरस्य विधानं भवति पूर्वस्वरविधानेन इति लिट् स्वरः प्रत्ययात् पूर्वम् उदात्ततां ददाति। तेन ईषत्करः दुष्करः सुकरः अत्र सर्वत्र क घटकः अकारः उदात्तः भवति उत्तरपदप्रतिस्वरविधानेन गतिकारोपदात् कृतिसूत्रेण। गतिकारकोपदात् किं? देवदत्तस्य कारकः देवदत्तकारकः अत्र षष्ठी समासः, शेषलक्षणः षष्ठी वर्तते। देवदत्तशब्दः अत्र कारकत्वेन अभिमतः नास्ति चेत् अत्र कर्तिकरणो कृत् इति सूत्रेण षष्ठी स्यात् तर्हि कारकत्वम् आगच्छेत्। किन्तु अत्र षष्ठी वर्तते षष्ठी शेष इति सूत्रेण, अतः अत्र षष्ठी समासः। फलतः अत्र देवदत्त इत्यत्र कारकत्वं नास्ति, फलः अत्र न प्रवर्तते। गतिकारकोपदात् कृत् इत्यत्र कृत् ग्रहणस्य का आवश्यकता? उच्यते कृत् ग्रहणं विस्पष्टार्थं, विशेषण स्पष्टार्थं विस्पष्टार्थम् इति वर्तते। तेन किं भवति? प्रपचतितरां प्रपचतितमाम् इत्यत्र तरवाद्यन्तेन समासे कृते पश्चातां तत्र सतिशिष्टत्वात् आम स्वरः एव भवति। अर्थात् अत्र गतिकारको पदाति सूत्रस्य अत्र प्रवृत्तिः न भवति। कथमिति? अत्र विस्पष्टार्थम् अत्येव उक्तं वर्तते। विस्पष्टार्थम् इत्यस्य य एवं प्रतिपत्तुम् असमर्थः तं प्रति विस्पष्टार्थं क्रियते। अर्थात् सम्यक्तया तस्य बोधनाय इति तात्पर्यं भवति। प्रपचति देशाद्यर्थं तु कृतग्रहणं दृश्यते एव। प्रपचति देशाद्यर्थम् इत्यत्र तु भवति। कथम्? अत्र तु शब्दः पक्षं व्यावर्तयति। अर्थात् प्रपचति कल्पं प्रपचति देशीयं यत् प्रपचति रूपम् इत्येतेषां ग्रहणं। प्रपचति ढेष्यादावर्थ इति प्रयोजनं यस्य तथा उक्तम्। एवं अत्रापि एवं उक्ते अत्र विस्पष्टार्थं कृतग्रहणं नास्ति, अपि तु प्रपचति देशादौ सतिशिष्ट स्वरान्तरं नास्ति,
तत्रायं स्वरः न बभेत् अवैतु अव्यय पूर्वपदी स्वर एव यथा स्यात् एवं रीत्या इति उक्तं वर्तते। तात्पर्यम् एवमस्ति यत् प्रपंचतराम इत्यादौ तर्वन्तेन समासे पश्चात् आम प्रत्ययः क्रियते तदा प्रत्ययग्रहण परिभाषाया पचित्तर शब्दस्यैव घान्तत्वेन ग्रहणं भवेत्। तत्र दोषः भवति सोपसर्गसंघातस्य एकपद्याभावात् आम प्रचित्तराम देवदत्त इत्यादौ आम एकान्तरमामन्त्रिमनन्तिके इत्येष विधिरत्र न भवितुमर्हति। अपितु अत्र शेषनिघातस्य प्रशब्दस्य न स्यात्। कथं भिन्नपदत्वात् तस्मात् प्रशब्दस्य आमन्त्वेन समासः अङ्गीकर्तव्यः न तर्वन्तेन तत्र समासः समुदायस्य प्रातिपदिकत्वे विभक्तौ एकपद्यं तत्र भवति। तेन स्वरेति दोषप्रसङ्गात् कृतग्रहणमपि त्यक्तव्यम् इति भाष्ये प्रपञ्चितमस्ति। इत्थं तत्र विचारः कृतः। अत्र पदमञ्जर्यामपि एवं भूतः विचारः समागतः। अधुना वयं भाष्यग्रन्थं पश्यामः। भाष्यकारः एतद्विषये किं प्रस्तौति किं विचारयति तावत् वदामः। भाष्यकारः अत्र कथयति यत् गतिकारकोपपदात् कृत् इति सूत्रे गतिकारकोपपदात् इत्यस्य ग्रहणस्य का आवश्यकता। केवलं कृत इत्येव सूत्रम् अस्ति। उत्तरपदस्य अनुवृत्तिर्भवत्येव आद्युदात्तस्यापि अनुवृत्तिर्भवत्येव। अत्र पूर्वपदे प्रकृतिस्वरः स्यात्। यतोहि गतिकारकोपपदात् इत्यस्मात् सूत्रात् प्राक् तावत् अत्र पूर्वं सूत्रं वर्तते प्रकृत्या भगालम्। तो प्रकृत्या भगालम् इत्यस्मात् प्रकृत्या इत्यस्य अनुवृत्तिर्भवति। उत्तरपदस्य अनुवृत्तिः पूर्वम् अस्त्येव। अतः उत्तरपदं समासे प्रकृतिस्वरं भवति इत्यर्थः स्वयमेव स्यात्। प्रकृत्या भगालम् इत्यस्मात् प्रकृत्या इत्यस्य अनुवृत्तेः सत्त्वात्। अतः गतिकारकोपपदात् इत्यस्य यद् ग्रहणं वर्तते तत् किमर्थम् इति प्रश्नः अत्र भगवता भाष्यकारेण उत्थापितः। तत्र भाष्यकारः समाददाति इह माभूत् परमं कारकं परम कारकम्। यतोहि तत् पुरुषसमासः नास्ति अपितु कर्मधारय समासः वर्तते। परम शब्दः अत्र न तु कारकं न च तत्र गतिसंज्ञकम्। फलतः तस्मिन् पूर्वपदे सति यत् उत्तरपदं यत् कारकं तस्य अत्र पूर्वपदस्य विधानं न भवितुमर्हति। इति गत्वा गतिकारकोपपदात् इत्यत्र गतिशब्दः कारकशब्दः रूपदत्वेन गृहीतः। गतिकारको इत्युच्यमानेऽपि यत्र प्राप्नोति एतदपि हि कारकम्। एवं गतिकारको इत्युच्यमानेऽपि यत्र प्राप्नोति एतदपि हि कारकं। कथं कारकं भवति। परमं च तत् कारकं परं कारकम्। यतोहि यत्र कारक शब्दः परम कारकम् अस्ति इत्युक्ते कारक शब्दः अत्र कर्तृत्वेन गृह्यते। तर्हि परम् इति शब्दोऽपि तद्विशेषणत्वात् अत्र कारकत्वं तस्य भवितुमर्हति इति मत्वा अत्र कथयति एतदपि हि कारकम्। इदं तर्हि देवदत्तस्य कारकं देवदत्तकारकम् अत्र न भवेत् इति कृत्वा अत्र गतिकारकोपपदात् इत्युक्तं वर्तते। उच्यते इदं चापि उदाहरणं परमं कारकं परम कारकम्। एतदपि उदाहरणम् एतस्य भवितुमर्हति। ननु चोक्तं गतिकारकोपपदात् इत्युच्यमानेऽपि यत्र प्राप्नोति एतदपि कारकम् अस्ति। उच्यते नैतत् कारकम्। कारकविशेषणम् एतद् वर्तते। यावद् ब्रूयात् प्रकृष्टं कारकं शोभनं कारकम् इति तावदेतत् परमं कारकम्। यथा प्रकृष्टं कारकं प्रकारकम् इति भवति। यदा शोभनं कारकं सुकारकम् इति भवति। एवमेव परमं कारकं परम कारकं भवति। विशेषणम् एतत् वर्तते। अत्र यथा हि पूर्वम् अस्माभिः उक्तम् अस्त्यादि क्रियाम् आदाय तत्र कारकत्वं यथा कारकस्य तथा विशेषणस्य भवितुमर्हति। यथा संप्रदानशब्दः न कारकरूपतां प्रतिपादयति तथा कारकशब्दोऽपि तदुक्तम्।
स्वशब्दैः अभिधाने तु सधर्मः नाभिधीयते। स्वशब्दैः अभिधाने तु सधर्मः नाभिधीयते विभक्त्यादिभिरेवासा बुककारः प्रतीयते। तात्पर्यं किमस्ति? तो स्वशब्दैः अभिधाने सधर्मः नाम विशेषणवाची शब्दः न विधीयते, सः तस्य अर्थस्य विधानं न करोति इत्यर्थः। विभक्त्यादिरेव असौ उपकारः, विभक्त्यादिभिरेव असौ उपकारः अर्थात् यादृशी विभक्ति विशेष्ये भवति तादृशे विशेषणे भवति, एवं विभक्त्यादिभिः एव असौ उपकारः प्रतीयते। एवं अत्र कथितवान् कैयटः अनेन पद्येन अत्र एवं च तद्विशेषण परम शब्दः भवति, फलतः कारकवाची न भवति, अतः प्रत्युदाहरणम् एतद् भवितुमर्हति। अत्र एतदपि हि कारकम् इति यत् उक्तं वर्तते तद्विषये कैयटः कथयति न हि अकारकस्य कारकशब्देन अभिधानं तथा तद्विशेषणस्यापि कारकत्वम् अस्त्येव। यथा घटं करोति भीष्मं घटं करोति, तथा अत्र घटशब्दस्य कर्मत्वं तथैव भीष्मशब्दस्यापि कर्मत्वं भवति। एवं यदा कारकम् अस्ति इत्युच्यते परमं कारकम् अस्ति इत्यत्र कारकम् इत्यत्र यथा कर्तृत्वं तथैव परम् इत्यत्रापि कर्तृत्वम् इति मत्वा अयं विचारः समागतः। अतएव अत्र षष्ठी समास विषयकः देवदत्तस्य कारकम् इत्यत्र उक्तम्। अत्र त्रिजगाभ्यां कर्तृ कारक षष्ठ्याः विधानं वर्तते इति धिया इत्युक्तं वर्तते। उत्तरं जातं शेष विवक्षायां षष्ठी यत्र कर्तृ च कारक षष्ठ्याः समास प्रतिषेधात् ये षष्ठी समासः भवत्येव। अर्थात् अत्र त्रिजगाभ्यां कर्तरि इति सूत्रेण अत्र षष्ठी विभक्तिर्नास्ति, अपितु षष्ठी विभक्तिः वर्तते शेषे षष्ठी इति सूत्रेण। तस्मात् हेतोः अत्र षष्ठी समासः षष्ठी इति सूत्रेण भवति, अन्यथा अत्र कारकषष्ठ्यादौ अत्र त्रिजगाभ्यां कर्तरि कर्तरि इत्यादौ अत्र समासप्रतिषेधः षष्ठी समासः न स्यात्। अग्रे तावत् विचारः प्रवर्तते अत्र अथ कृतग्रहणं किमर्थम्? सूत्रे कृतग्रहणं किमर्थं कृतम्? इयमाभूत् निष्कौशाम्बिः निर्वाराणसीः। निष्कौशाम्बिः इति निष्कौशाम्बिः इति शब्दः, वाराणसी इति शब्दः कृदन्तं नास्ति, तत्र न भवेत् इति कृत्वा अत्र कृतग्रहणं कृतं वर्तते। यतो हि अत्र यत् क्रियायुक्ताः प्रादेः तं प्रत्येव गत्युत्सर्गाः भवन्ति, अतः अत्र निष्क्रान्तः कौशम्ब्याः निष्क्रान्तः वाराणस्याः इति तत्र निष्कौशाम्बी निर्वाराणसी इत्यत्र तत्र अत्र क्रम उधात् विषये तस्य उपसर्गत्वं वर्तते, एतत् प्रति नास्ति। एवं मत्वा अत्र विचारः वर्तते। क्रमणक्रियापेक्षा अत्र निशागतित्वं वर्तते इति एवं अत्र उक्तमस्ति। अत्र उच्यते गत्यादिभ्यः प्रकृतिस्वरत्वे कृतग्रहणानर्थक्यम् अन्यस्य उत्तरपदस्य अभावात् इति अत्र कथयति वार्तिककारः। अत्र गत्यादिभ्यः प्रकृतिस्वरत्वे कृतग्रहणम् अनर्थम्। गत्यादिभ्यः प्रकृतिस्वरत्वे तथा गत्यादिभ्यः परस्य कृदन्तस्य प्रकृतिस्वरत्वे अत्र कृतग्रहणस्य आवश्यकता नास्ति। किं कारणं? यतो हि अन्यस्य उत्तरपदस्य अभावात्। गतेः अनन्तरं कारकात् अनन्तरं कृदन्तपद भिन्नं पदं किमपि अस्त्येव नहीं। विशेषणं यद् भवति इतरवारकत्वेन भवति, अत्र यस्य वारणस्य तादृशः तथा भूतम् इतरं किमपि नास्ति। अतः कृतग्रहणं किमर्थम् इति प्रश्नः जागर्त्येव। न हि अन्यद् गत्यादिभ्यः उत्तरपदमस्ति अन्यतः कृतः, अर्थात् कृतं विहाय किमपि अन्यत् उत्तरपदं नास्ति। तत्र गत्यादिभ्यः पर उत्तर तत्र किम उत्तरपदं नास्ति। किं कारणं? धातोर्हि द्वये प्रत्ययः विधीयन्ते, तिङः कृतश्च। धातोः केवलं तिङ् प्रत्ययः विधीयते अथवा कृत् प्रत्ययः विधीयते। तत्र कृतः सह समासः भवति, तिङः सह न भवति। तत्र कृतग्रहणं विना भी अत्र कृतः एव ग्रहणं स्यात्, अतः कृतग्रहणम् आवश्यकं नास्ति।
ननु चेदानीम उदाहृतं निष्कौषाम्ये निर्वाराणसी तर्हि कथं तत्र प्रवृत्ति स्यात् उच्यते यत् क्रियायुक्ताः तं प्रत्युपसर्गसंज्ञे भवतः न निशा कौशाम्बी शब्दं प्रतिक्रियायोगः अत्र कौशाम्बी शब्दं प्रतिक्रियायोगः नास्ति अतः अत्र प्रवृत्तिर्न भवितुमर्हति तदा उच्यते कृत् प्रकृतौ वा गतित्वादधिकारार्थं कृतग्रहणम् अर्थात कृत प्रकृतौ तर्हि गतित्वात् अधिकारार्थं कृतग्रहणं कर्तव्यम् कृत प्रकृति ही धातु कृत प्रकृतौ तर्हि गतित्वात् अधिकारार्थम अत्र कृत ग्रहणं कर्तव्यम् कृत प्रकृति ही यस्य एवं क्षमतां कृत कृतः प्रकृति कृत प्रकृति कृत इति कृत अर्थात कृत प्रत्यय से प्रकृति का भवति धातुः भवति तो धातुं च प्रतिक्रियायोगः तत्र यत् क्रियायुक्ताः प्रादयः तं प्रत्येव गतिसंज्ञकाः भवन्ति इति नियमस्य सत्त्वात् प्रणीः उन्नीः अत्र स्यात् इह न स्यात् प्रणायकः उन्नायकः इत्यत्र यतो हि धातोरेव ग्रहणम् अत्र वर्तते प्रणीः उन्नीः तत्र यदा प्रणीयते इति प्रणीः उन्नीयते उन्नीयत क्युप् प्रत्ययः क्युप् प्रत्ययः कृते प्रणीः उन्नीः इति भवति अत्र धातु तथा वर्तते कृत प्रकृतित्वेन अतः तत्र स्यात् प्रणायकः पुन्नायकः अत्र तु प्रत्ययोऽपि वर्तते तर्हि धातु प्रत्यय समुदाय परिग्रहार्थम् अत्र कृतग्रहणं क्रियते अन्यथा केवलं धातोरेव ग्रहणं स्यात् धातौ एव उत्तरपदे स्वरः स्यात् धातु प्रत्यय समुदाय भूतस्य तथा रूपस्य अत्र न स्यात् यतो हि कृत प्रकृतौ एव ग्रहणं स्यात् कृत प्रकृति तेन केवलं धातोः ग्रहणं भवति अन्यस्य ग्रहणं स्यात् एतदर्थम् अत्र कृत ग्रहणम् आवश्यकम् इति प्रतिपादितवान् भाष्यकारः तद्विषये पुनः उच्यते एतदपि नास्ति प्रयोजनं यत् क्रियायुक्ता इति नैवं विज्ञाते यस्य क्रिया यत् क्रियायुक्ताः तं प्रतिगतिसंज्ञे भवतः इति कं तर्हि कीदृशः विग्रहः अत्र कार्यः या क्रिया यत् क्रिया या चासौ क्रिया इति या क्रिया यत् क्रियायुक्ताः तं प्रतिगत्युपसर्गसंज्ञे भवतः न च कश्चित् केवलः शब्दः अस्ति यः तस्यार्थस्य वाचकः स्यात् केवलः तस्यार्थस्य वाचकः नास्ति इति कृत्वा कृदधिकस्य भविष्यति अर्थात नापि केवलः प्रकृतिः प्रयोक्तव्या न च केवलः प्रत्ययः इत्युक्ते केवलः शब्दः इत्युक्ते केवलः प्रकृतिरूपः केवलः प्रत्ययरूपः शब्दः न प्रवर्तते यतो हि सः कस्यापि अर्थस्य वाचकः लोके न भवति इति कृत्वा तस्यार्थस्य वाचकः यः भवति कथं भूतः वाचकः भवति कृदधिकस्य भविष्यति अर्थात अत्र कृत प्रत्ययः तस्य या प्रकृतिः तथा भूतः शब्दः प्रकृति प्रत्यय विशिष्टः स एव अत्र वाचकः भवति तस्यैव ग्रहणमत्र स्यात् धातुरेव क्रियावाच्य इति तमेव प्रतिगतिसर्गसंज्ञा भवति किन्तु तत् क्रियालक्षणमर्थं प्रति गत्युसर्गसंज्ञा भवति इति यः प्रयोगः अत्र साहितः केवलः क्रियाः व्यवहारस्य अभावात् अत्र तादृशकृतप्रत्ययान्तः शब्दः गृह्यते एवं रूपेण तस्य ग्रहणं स्यात् पृथक्तया अत्र कृतग्रहणस्य आवश्यकता नास्ति इति प्रतिपादितम् तत्रोच्यते ननु चायं तस्यैव अर्थवाचकः प्रणीः उन्नीः तस्यैव अर्थस्य वाचकः भवति एषोऽपि हि कर्तृविशिष्टस्यैव वाचकः अयं तर्हि तस्यैव अर्थस्य वाचकः प्रभवनम् इति अत्रापि तथैव स्यात् अतएव अत्र प्रभवनं तस्यैव अर्थः अर्थात् क्रिया एव वाचकः भवति कथं प्रभूयते इति प्रभवनम् अत्र भावे लुट् विधानं वर्तते भावः क्रियामात्र विषयता अत्रापि वर्तते भावे लुट् विधानात् कारका संसृष्टेस्यैव क्रिया विधीयते तत्र तु तस्मात् अत्र कृतग्रहणं कर्तव्यम् उच्यते यदि कृतग्रहणं क्रियते आमन्ते स्वरो न प्राप्नोति प्रपचति तराम प्रजलपति तराम प्रजलपति तमाम अत्र अमन्तमपि भवति कृदन्तं तर्हि तत्रापि स्वरव्यवस्था स्यात् प्रश्नः भवति असत् पुनः कृतग्रहणे क्रिया प्रधानम् आख्यातं तस्यातिशये तत्तर्व उत्पद्यते तरवन्ता स्वार्थे आम प्रत्ययः तत्र यः क्रियायुक्ताः
इति भवत्येव संघातम प्रतिक्रिया योगः संघातम समुदायं प्रति अर्थात प्रजल्पति इत्यत्र जलपतितराम इति प्रो इत्यस्य प्रपचितराम इत्यत्र प्रो इत्यस्य प्रजल्पति तमाम इत्यत्र प्र शब्दस्य गतित्वं भवति न कश्चित् केवलः शब्दोऽस्ति यः तस्यार्थस्य वाचकः स्यात् केवलः तस्यार्थस्य वाचकः नास्ति इति कृत्वा अधिकस्य भविष्यति अर्थात् सम्पूर्णस्य तत्र ग्रहणं स्यात् तत् पुनः प्रश्नः भवति ननु चायं तस्यार्थस्य वाचकः प्रभवनम् इत्यत्र किं स्यात् एषोऽपि हि द्रव्यविशिष्टस्य वाचकः कथं द्रव्यस्य विशिष्टस्य वाचकः भवति कृतविहिताभावात् द्रव्यवत् प्रकाशते कृतविहिताभावः द्रव्यवत् भवति क्रियावत् भवति एवं रूपेण अत्र चिन्तितं तो एवं रीत्या अत्र कृतग्रहणस्य प्रत्याख्यानम् अत्र भगवता भाष्यकारेण कृतम् तो एतद् विषये चिन्तनीयमस्ति किञ्चित् यत् कृतग्रहणस्य प्रत्याख्यानम् अत्र भवति न वा यद्यपि भाष्यकारः सम्यक्तया तस्य प्रत्याख्यानं कृतवान् तस्य आवश्यकता नास्ति यत् कृतग्रहणं विनापि एतत्र कार्यं भवितुम् अर्हति अत्र कैयटः एतद् विषये किं कथयति अथ च उद्योतकारः एतद् विषये किं चिन्तयति तावत् वयं पश्यामः यतो हि महान्तः विद्वांसः वर्तन्ते अत्र प्रपचिततराम् इति विषये कैयटः कथयति प्रशब्दस्य आमन्तेन समासः गतिकारकोपदात् कृद्भिः सह समासस्य प्राक् उत्पत्तेः इत्यस्य तु अयम् अर्थः यदा गत्यादीनां कृद्भिः सह समासः भवति तदा प्राक् उत्पत्तेः न तु कृद्भिरेव समासः तेन तद्धितान्तेनापि सुत्पत्तेः समासः प्रवर्तते इत्युक्तम् अत्र यत् कथनं वर्तते तदेव अव्याप्ति प्रसंगात् प्रत्याख्यातं कृतग्रहणम् अत्र कृतविहितो भावः द्रव्यवत् भवति क्रियावदपि इति यत् भाष्यकारस्य कथनं तेन अत्र कैयटः कथयति तेन भोक्तुं पाकः इत्यादौ क्रियोपदाश्रयः प्रत्ययः तदेवम् अव्याप्ति प्रसंगात् अत्र कृतग्रहणं प्रत्याख्यातम् इत्युक्तम् नागेशभट्टः अत्र किं कथयति परे तु कर्तृविशिष्टस्य इत्यस्य कर्तृविशेषण क्रियावाचकः कर्ता विशेषणं यस्य तथा भूतस्य कर्तृविशेषणवाचकः क्रियावाचकः अत्र शब्दः भवति प्रयाणकतः अविशेष इत्यर्थः प्रभवनम् इत्ययं तु शब्द विशेषतया तस्यैव अर्थस्य वाचकः कृतग्रहणं कर्तव्यम् इति सिद्धान्तिना उक्तेः एकदेशिना प्रवितराम् इति समासः शङ्किते संकान्तम् एव भाष्यम् तात्पर्यमेवं वर्तते यत् कृतग्रहणम् अत्र यत् प्रत्याख्यातं तद् वस्तुतः एकदेशिना कृतं वर्तते भगवता भाष्यकारेण समासं तत्र तथा न कृतम् एतद्विषये अत्र नागेशः कथयति समाधिषु निघात विधायके तिङ्ग्रहण प्रत्याख्यानात् अव्ययपूर्वपति स्वरतः परत्वात् तेन प्रशब्दस्य निघाते सिद्धे न अनेन तत्रार्थः इति गूढार्थात् प्रपचति तराम इत्यादिषु स्थलेषु वस्तुतः तत्पुरुषे तुल्यार्थिति सूत्रेण अव्ययपूर्वपदत्वमादाय पूर्वपदप्रत्यस्वर विधानं भवति एतत्सूत्रस्तत् प्रवृत्तिरेव नास्ति अतएव अत्र नार्थः कृतग्रहणीति भाष्ये न कथितं वर्तते केवलं तथा एव उक्तं चेत् अत्र तस्य प्रत्याख्यानं स्यात् तर्हि नार्थः कृतग्रहणीति भाष्योक्तिः स्यात् किन्तु तथा न कृतं वर्तते तस्मात् क्रियाविशेषणबोधजनकेनापि समासे स्वरप्रवृत्त्यर्थम् अत्र कृतग्रहणं करणीयमेव इति सम्यक्तया नागेशः कृतग्रहणस्य तत्र समर्थनं विदधाति अथ च कृतग्रहणे अतिव्याप्ति निराशा इत्यादि विषयः यः भाष्यग्रन्थः स एकदेशी भाष्यग्रन्थः वर्तते तस्य विषये कथयति किञ्च प्रधानभूतशुद्धक्रियाबोधक
बोधकेत्रैव स्यात् न तु क्वापि कृदन्ते इति कृद्ग्रहणम् आवश्यकं तात्पर्यं वर्तते यत् प्रधान क्रिया शुद्ध बोधकं स्वरूपं प्रकारकं प्रणीहि प्रभवनम् इत्यादौ वर्तते प्रपचतितराम् इत्यत्र नास्ति इति कृत्वा एतस्य प्रवृत्तिर्न भवति शुद्ध कृद्ग्रहणस्य यत्र स्थितिः वर्तते तदैव एतत् सूत्रं प्रवर्तते तेन भोक्तुं गतः भोक्तुं पाकः इत्यादौ न भवति एवं रूपेण अत्र सम्यक्तया चिन्तितम् अत्र नागेशभट्टेन तदेव शोभनम् अथ च भाष्यस्य तद् स एव आशयः एवमेव अत्र स्वीकरणीयः अतः कृद्ग्रहणस्य प्रत्याख्यानं न भवति इति निश्चप्रचम् अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।